नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मस्थायै नमो नमः। कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मस्थायै नमो नमः। सर्वसम्पत्स्वरूपाय सर्वदात्रै नमो नमः। पद्मासनयै पद्मिन्यै वैष्णव्यै च नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदायिन्यै हर्षदायै नमो नमः। कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै पद्मायै च नमो नमः। सम्पत्यधिष्ठातृदेव्यै च महादेव्यै नमो नमः। शस्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे या महालक्ष्मी लक्ष्मी क्षीरदसागरे स्वर्गलक्ष्मीरिन्द्रगृहे राजलक्ष्मीर्नृपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभि सा गवां माता दक्षिणायज्ञकामिनी सर्वधारा अदितिर्देव माता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता वरदा च त्वं हि विष्णु स्वरूपा च सर्वधारा वसुन्धरा शुद्ध सत्त्व स्वरूपा त्वं नारायण परायणा क्रोध हिंसा वर्जिता च वरदा च शुभानना परमार्थ प्रदा त्वं च हरिदास्य प्रदा त्वया वीणा जगत्सर्वं भस्मीभूतमसादकं जीवन्मृतं च विश्वं च शवतुल्यं त्वया विना सर्वेषां च परामाता सर्वबान्धवरूपिणी त्वया विना न संभावो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्तया युक्तः सबन्धव धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा त्वं सर्वदा माता सर्वेषां सर्वविश्वतः मातृहीनः स्तनं त्यक्त्वा शिशुर्जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्न स्वरूपा त्वं प्रसन्ना मे भवाम्बिके वैरग्रस्तं च विषयं देहि मह्यं सनातने वयं यावत् त्वया हीना बन्धुहीनश्च भिक्षुकः सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि यशः कान्तिं च देहि मे कामं देहि मतिं देहि भोगं देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यं मीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च इत्युक्त्वा स महेन्द्रश्च सर्वैः सुरगणैः सह प्रणनाम सा सुनेत्रा मूर्ध्ना चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। वायुर्देवश्च सन्तुष्टः स्वं स्वं स्थानं च नारद। देवी ययो हरिक्रूरं दृष्टा क्षीरोदशायिनः। ययतुश्चैव स्वगृहं ब्रह्मशानौ च नारद। दत्त्वा शुभशिषं तौ च देवेभ्य प्रीतिपूर्वकम्। इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणाम्। सिद्धस्तोत्रं यदि पठेत् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः।